નમસ્કાર વિદ્યાર્થી મિત્રો, વેદ ડિજિટલ એજ્યુકેશનમાં આપનું સ્વાગત છે। આજે આપણે ધોરણ 7 વિષય સંસ્કૃતના પાઠ 5ના સ્વાધ્યાય સોલ્યુશન વિશેની ચર્ચા કરીશું। જો ચેનલમાં નવા હોય તો ચેનલને સબસ્ક્રાઇબ કરજો જેથી આવી તમામ માહિતી મળતી રહે। પ્રશ્ન 1, નીચેના શબ્દોનું મોટેથી ઉચ્ચારણ કરો। પહેલું, ઉષ્ટ્રભાતઃ, વક્રઃ, ચક્ષુઃ, લજ્જા, પુચ્છમ, દ્રષ્ટાવઃ, स्वास्थ्यं, ग्रीवा, शक्रोति, स्वाभिभक्त, अमंत्रमक्षरम, मूलन, नैषधम, योजस्कस्त्रम। प्रश्न 2, पाठ वांचीने नीचेना प्रश्नोना उत्तर संस्कृत आपो अने लखो। पहेलो, उष्ट्रः स्वभावेन कीदृशः अस्ति। उष्ट्रः स्वभावेन वक्रः अस्ति। बीजु, उष्ट्रः वृक्षस्य उपरि कं पश्यति। उष्ट्रः वृक्षस्य उपरि एकं शुकं पश्यति। त्रीजु, उष्ट्रः शुकाय किं कथयति। उष्ट्रः शुकाय कथयति, हे शुक, तव चक्षु वक्रः अस्ति। विडियोने आगळ वधारता पहेला आपणी एप्लिकेशननी माहिती लई लईए। प्ले स्टोर में जईने वेद डिजिटल एज्युकेशन नामनी एप्लिकेशन तमे डाउनलॉड करी शको छो। त्यारबाद बताव्या मुजब पेजमां तमे तमारो मोबाइल नंबर डायल करीने सेंड ओटीपी आपवाथी पेज खुलशे। तेमां एक्जाम पेपरमां एकम कसोटीना पेपरो जोवा मळशे। आ पेज खोलता दरेक धोरणो जोवा मळशे। कोईपण धोरण पर क्लिक करवाथी तेमना विषयो जोवा मळशे। कोईपण विषय पर क्लिक करवाथी तेमना पाठ जोवा मळशे अने पाठ पर क्लिक करवाथी पाठनी समजूती, स्वाध्याय सोल्यूशन, स्वाध्याय पोथी सोल्यूशन, अभ्यास सोल्यूशन અને ગાળા સ્વાધ્યાય પોથીના સોલ્યુશનો જોવા મળશે। વિડિયોને આગળ વધારતા ચોથું, કસ્ય પુચ્છમ વક્રમ અસ્તિ, કુકરસ્ય પુચ્છમ વક્રમ અસ્તિ। પાંચમું, કહ મનુષ્યવાણી વક્રતુઃ શક્રોતિ, કસ્ય ગ્રીવા વક્રા। તો જવાબ આવશે શુકઃ મનુષ્યવાણી વક્તુઃ શક્રોતિ, બકસ્ય ગ્રીવા वक्राः च। छठुं, कः मरुभूम्याः नृपः अस्ति। उष्ट्रः मरुभूम्याः नृपः अस्ति। सातमुं, कस्य स्वामिभक्ति प्रचलिता। कुक्करस्य स्वामिभक्ति प्रचलिता। प्रश्न 3, नीचे आपेला विधानोमांथी सामे बोक्समां पाठने आधारे जो साचुं होय तो आम अने खोटुं होय तो न लखो। पहेलुं, शुकः स्वभावेन वक्रः अस्ति। तो जवाब आवशे न। शुकस्य चक्षु वक्राः अस्ति। जवाब आवशे आम। वक्रः मनुष्यवाणी किं वकृषवति। तो जवाब आवशे न। शुक्रस्य एकाग्रता प्रचलिता अस्ति। तो जवाब आवशे न। उष्ट्रः मरुभूम्याः नृपः अस्ति। तो जवाब आवशे आम। प्रश्न 4, कोष्टक में आपेला शब्दों उपयोग करी वाक्य बनाओ। पहलू, शुकः जलम पीबति। बीजु, अहम मोदकम खादामि। त्रीजु, किशनः पुस्तकम पठति। चौथु, माला लज्जाम अनुभवति। प्रश्न 5, उदाहरण मुजब वाक्य बनाओ। पहलो, अमिता शिशुः खाली जग्या किंतु निर्भया अस्ति। बीजु, नीमवृक्षः तितकः किंतु गुणकारी अस्ति। रुग्णालयः लघुः किंतु स्वच्छः अस्ति। पर्वतः दूरे किंतु रमणीयः अस्ति। कोकिलः कृष्णः किंतु मधुरभाषी अस्ति। प्रश्न 6, उदाहरण मुजब विधान बनाओ। पहलो, एकः शुकः तस्य मनुष्यवाणी प्रचलिता। बीजु, एषः कोकरस्य तस्यः स्वामिभक्ति प्रचलिता। त्रीजु, सः राष्ट्रपिता तस्य संकल्प शक्ति प्रचलिता। चौथु, सा शिक्षिका तस्याः कार्यनिष्ठा प्रचलिता। पांचमु, सः छात्रालयः तस्य व्यवस्था प्रचलिता। थैंक यू।